अध्ययनम् अध्यापनं यजनं याजनं दानम् आदानं च एतान् एषु निरताः भवन्ति स्मार्ताः ब्राह्मणाः षड्कर्मनिरताः। आगमिकाः भवन्ति मारणमोहन उच्चाटन विद्वेषण मारणमोहन वश्य स्तम्भन उच्चाटन विद्वेषण येषु षट्कर्मसु निरताः भवन्ति आगमिकाः। अतएव यथा प्रायश्चित्तादि विधान यथा अभिचारादि विधानम् आगमेषु वर्तते अथर्वणे तद्वत् इहापि अनुरूपं भवति, किन्तु अत्र मन्त्राणां विनियोगेन एवं भवति। तो अस्य अंकुश स्मरबाणानां बीजाद्यं शक्तिपाशयोः सहस्रं प्रजभेदेनां विद्येशीं वीरमानसः। वीर इति अत्र वीरमानसः विमर्शं विकल्पं वा ईरयति इति वीरमानसः। एतद्यन्त्रं मदालिप्तं प्रगमातङ्गयोः परं सर्वार्थसाधकं मूर्धनिकरे क्याविद्युतं नारायण। मूर्धनि धित्वा अस्य जपादिभ्यः अंकुशस्मरबाणानां पाशस्य अंकुशः स्मरबाणानां स्मरबाणा यां रां लां वां सां भवन्ति भगवत्याः द्रां द्रीं क्लीं ग्लौं सः भवति कामेश्वरस्य पंचबाणाः। एतान् अंकुशस्मरबाणानां बीजाद्यं शक्तिपाशयोः शक्तिपाशयो पाशः ह्रीं अंकुशः क्रौं एतेषां यदि एकसहस्रवारं जपः क्रियते प्रजपेत एनां विद्येशीं वीरमान एनां विद्येशीम् उपरियुक्तां विद्येशीम् अत्र यतो हि प्रकरणम् अस्य किं नामधेय त्वरिताम्बिकायाः प्रकरणं चलति स्म। अत एव विद्येशीं नाम त्रिपुरां मन्त्रं पाशाङ्कुश इत्यादिभिः सम्पुटितम् एकसहस्रं प्रतिदिनं जपेत् चेत् स तु विद्येशीं प्रजवेदेनां विद्येशीं मानसा वीरमानसः वीराचार्यम् अनुसृत्य यदि अस्य जपः क्रियते चेत् तर्हि उपर्युक्ताः सर्वविधा विसिद्धयः प्राप्यन्ते। न ये अपरः अविचारार्थं मारणार्थम् एका विद्या वर्तते तस्यात्र आसीत् उल्लेखः। प्रोक्तं निग्रह चक्रमन्तकपुर प्राप्तिप्रदं वैरिणां मन्तकपुरः यमसदनं वैरिणां निग्रहार्थम् एकं निग्रहचक्रम् अग्रे वक्ष्यति। तत् कीदृशं भवति? काली मार रमा काली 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 न मोक्षक्षमो नलि। अत्र ये यथा विपरीतं पठित्वे अपि तादृशम् एव भवति, सकृद्विलोमेन पठितेपि तादृशम् एव। तावदेव दया यागे गेया यादव देवता। तो अत्र यदि विपरीतं पठेत् तर्हि अपि तावदेव दया यागे, यदि अनुलोमं पठ्यते गेया यादव देवता, तावदेव दया यागे गेया यादव देवता। तो एवमेव अस्य कश्चित् ये बन्धः वर्तते, ये मुरजादिबन्धः। तो मामोदीत तदे मोमा रक्षत्वर त्वरक्षर एकैकं पदं विपरीतम् और तादृशं भवति। यमापाट यमापाट टपाया टवामाय यमापाट टपामाय माटटोट टमोटमा पामो भू रिरि भूमोपा टटरी स्वस्वटरी टट। अनेन मन्त्रेण अस्य कोष्टकं कोष्टकानि निर्माय तस्मिन् यन्त्रं ककार लकार मकार रकार इत्यादिकं लिखित्वा यदि शीसपट्टे अंशुके शावे शावे करपटे पाषाणके वा विलिखतु मतिमान् काकपक्षेण यन्त्रं वह्नेर् विण् विण् अत्र मन्ये मधुच्छिष्टं यदा विट्
वर्णेर्विडंगारः शावः विण्णिम्ब निर्यासक विषमसी भी। वन्नेर विण अर्थात ये चिता धूमई चिता चिता तस्य अंगारेभ्यः निम्ब निर्यासक विषमसी भी। निम्ब वृक्षस्य निर्यासकश्चित् निर्यासः भवति आयसः। यद् आयसः भवति लौहं लौह असिभिः लौह मसिभिः मसिभिः मसिः अर्थात तस्य ये निर्माय वन्नेर वन्य निम्ब निर्यासक विषमसिभिः विषवृक्षेण विषिभ्यः असिं निर्माय तत्र असि मसिः नाम ये इंक स्याही इति देशभाषायां तादृशं निर्माय सीसपट्टे अंशुके वा सीसकपट्टे फलके अंशुके वस्त्रखंडे शावे वस्त्रखंडे पाषाणके वा विलिखतुमतिमान् काकपक्षेण यंत्रम एनम यंत्रम काली मार रमा काली इति मंत्रम यंत्रम विलिखे। वाल्मीकि चत्वरे वा अक्षगतरुविवरि निदध्यादरापि यंत्रम लिखित्वा सीसके अंशुके वा काकपिच्छेन काकपिच्छस्य लेखनीं निर्माय तेन एनं यंत्रम विलिखित्वा यदि वाल्मीकि चत्वरे यत् चत्वरः चतुष्पथे यद्वा अक्षगतरु अक्षोटवृक्षस्य विवरे एनं यंत्रं लिखित्वा निदधापि तदानीं तस्य शत्रवः मृत्युं प्राप्नोति भूयादवयव विकलो व्याधितः पातितो वा चक्रे चक्रे चाष्टाष्टपादे काली शिवयातु धानखण्डाद्यम्। तत्र व्याधिता वा भवति व्याधिग्रस्ता वा भवति पतति वा ये तत्र रथ इत्यादिभ्यः अति अवयव विकलाः तस्य अंगेषु वैकल्यं भवति पक्षाघातादिभ्यः सातीव दारुणां यातनां प्राप्नोति मृत्युं वा प्राप्नोति मृद सा म्रियते वा। एवं यंत्रं लिखित्वा चक्रे च अष्टाष्टपादे एकं चक्रं विलिख्य तस्मिन् अष्टपदे अर्थात चतुष्षष्टि कोष्ठानि तत्र भवन्ति। काली शिवयातु धानखण्डाद्यं तत्र काली शिवः मारः रमा काली मार रमा काली इत्यादि खण्डपूर्वकं यमदहनादिवीतं यमदहनं चिता अग्निना वीतं विलिख्य तेन शिवांशुकं विनीत्य यमदहनादि अक्षतरुविवरे अक्षतरोः अक्षौट एव तावत् भवति अक्षौटतरोः विवरे अस्य हिन्दी व्याख्यायां कीदृशो अर्थः कृतं तत्तवलोकयामः। अक्षौट एव अखरोट इति देशभाषायां यस्य दशरेखात्मकं निग्रहयन्त्रम् एवं विधा भवति। अत्र अष्टाष्टकम् अष्टकोष्ठानि निर्माय एनम् अत्र वर्तते। एतो तत्त्वरितायाः अस्मिन् कोष्ठानि निर्माय प्रतिकोष्ठस्य अग्रे शूलं निर्माय एवं विधं यन्त्रं विलिख्य अस्य मध्ये सर्वमध्ये त्वरिता इति ये अस्य कालीमार मन्त्रः अपि त्वरितायाः एव वर्तते। त्वरिताम्बिकायाः इनं मन्त्रं लिखित्वा तदनन्तरं 32 अक्षर काली मन्त्रस्य यममन्त्रस्य लिखित्वा तदनन्तरं शीर्षक इत्यस्य यद्वा कर्पट मृतकस्य कर्पटवस्त्रे वा पाषाणेन वा काकपिच्छेन लिखेति चेत् तस्य अनुष्ठातुः म्रियन्ते। मारणविधानम् अत्र आगमे मारणम् अभिविधीयते। मारणे सति तत्र मारणं भवति
क्वचित् न ब्राह्मणः हन्यात् इत्यपि वाक्यं उपलभ्यते। ब्राह्मणेन अन्यत् शस्त्रादिप्रयोगः न करणीयः। तो तत्र अविचारादीनाम् अपि विधानं वर्तते, किन्तु निषिद्धत्वात् अस्य शेनयागादिवत् शेनयागं कृत्वा तदनन्तरम् तस्य प्रायश्चित्तं विधीयते, तद्वद्यः अपि प्रायश्चित्तम् एव विधीयते। चक्रे चाष्टाक्षपादे वर्तते अपरः मन्त्रः वर्तते श्रीसायाम। वैतामातुः अपरः मन्त्रः वर्तते चक्रे चाष्टाष्टपादे अष्टाष्टपदे काली शिवयातुधानखण्डाद्यं यमदहनानिलवीतं विलिख्य विषदण्डे मरकटीयुक्तं जप्तमघो अधोगमे तत यन्त्रं यत्र तु देशे विनिक्षिपेत् मन्त्री तत्रोपद्रवनिखिलं दिनसहस्रमात्मना भवति। तत्र दिनशः यत्र शत्रूणां राज्ये एनं मन्त्रं विलिख्य और तत्र निक्षिपेत तत्र शत्रोः राज्यं नश्यति। तो इतो हि राजप्रश्रयेणैव अस्य विनियोगः प्रयोगः वा क्रियते। अतः स्वातन्त्र्येण अस्य अनुष्ठानादिकं न विधीयते, राजाज्ञया विधीयते और अस्य अत्र तु केवलम् अस्य अध्ययनमात्रं भवति। चक्रे चष्टाष्टपादे नवरेखात्मके चक्रे चतुष्षष्टिकोष्ठकयुतं चक्रं निर्माय अष्टकोष्ठात्मकं ईशान नैऋत्यकोणयोः तत्र आद्यायाः मन्त्रं लिखित्वा आग्नेये वायव्यकोणे अष्टाष्टखण्डे यममन्त्रं विलिख्य अस्य कुचला विषदण्डिः भवति। कुचेला विषतिन्दुक इत्यपि पर्यायः। कुचिला ब्रह्मदण्डी कश्चित् तत्र औषधिर्वर्तते। मरकटी अपामार्गः येषां रसेन संलिप्य काली यम इति मंत्राणां दश सहस्र जपं विधाय जपपूर्वकं तं यन्त्रम् अभिमन्त्र्य एनं यन्त्रम् अधोमुखं यत्र क्वापि यस्य कस्यापि राज्ये यदि निक्षिप्यते तत्र प्रतिदिनं उपद्रवं भवति, शान्तिर्न भवति। ये दशरेखात्मकः यन्त्रः ईदृशः भवति। अत्र विपरीतम् अवलोक्यते। श्रीसा माया यामासाश्रे। तो एवं खण्डेषु एकाशतीषु अति दशरेखात्मकमन्त्रानुग्रह एतावता तो तस्य शत्रूणां राज्ये प्रत्यहम् उपद्रवः भवति। और यदि केनचित् स्वकीये राज्ये एवं विधं यन्त्रं निर्माय निक्षिप्तं तस्य कृते अनुग्रह यन्त्रं निर्माय तस्य उपद्रवाणां प्रशमनं भवति। खण्डेषु एकाशीति मध्येन्दुकसाध्यं जुंसा पूर्वं दिक्स्थ चतुःपङ्क्तिषु शैखं लिख्या लक्ष्मीं शिष्टचतुष्षष्टिषु विद्वान् ईशाद्यं कन्यादि च बाह्ये त्वरिताख्यं। त्वरिता मातुः सौभाग्यदायकम् अनुग्रहचक्रं निर्माय दशरेखाः तिर्यक्, दशरेखाः ऊर्ध्वः, दशरेखाः तिर्यक् एवं निर्माय कति कोष्ठाः भवन्ति? एवं निर्माय भवन्ति 81 कोष्ठान् निर्माय सर्वमध्ये जुंसः अर्थात मृत्युभिद यंत्रं विलिखेत्। मध्ये मृत्युजित यंत्रं लिखेत्, मंत्रे मृत्युजित यंत्रं विलिखेत्। तदनन्तरं मध्ये मृत्युजित यंत्रं विलिखेत्, तस्य परितः ठकारं बम ठकारः बकार अस्य मध्ये साध्यनाम यस्य
उपरि कश्चित् विचारः क्रियते एवं विधा विचारः तस्य अविचारादि प्रशमनार्थं साध्यस्य विधानं लिखित्वा ईशानकोणकोष्ठम् आरभ्य चतुष्षष्टिकोष्ठेषु द्वात्रिंशदक्षरात्मकं मन्त्रम् अर्थात् श्रीसामाया यामा सा श्री सा नो याज्ञे ज्ञेया नो सा माया लीला लाली यामा लाली यामा याज्ञे याज्ञे लाली लीला ज्ञेया। तो अस्य द्विरावृत्तिः कृत्वा चतुष्षष्टिकोष्ठानि पूरयेत्। एवं कृते सति अस्य नाम भवति किम् अस्य नाम भवति अनुग्रहयन्त्रम्। दिग्दिगसंस्थाम् अस्त्रपदा अस्तपदा आविर वषडान्तां मेदोमाला वेष्टित बिम्बं घटवीतं पदमस्तं तत् पंकजराज वदनान्तं प्रोक्तं चक्रं सम्यगथानुग्रहसंज्ञम्। अस्य द्वितीयम् अनुग्रहयन्त्रं वर्तते। षोडशकोष्ठेषु नैऋत्यकोणम् आरभ्य यदि जुंसा वषट् इति लिखित्वा तदनन्तरं यन्त्रस्य बाह्यदिक्षु त्वरितामन्त्रस्य अत्र त्वरितामन्त्रस्य फट् इति स्थाने वषट् इति लिखित्वा अत्र त्वरितामन्त्र त्वरिते वषट् एवं लिख्यते। खण्डेषु एकाशीति एवं कथं लिखेत् कलशमुखे अंकिते अनेन एनं यन्त्रं घटस्य उपरि हितम् इव यद् घटस्य तत्र एवं चित्रं निर्माय घटं निर्माय तस्योपरि यन्त्रं स्थापितम् इति लिखेत्। तत्र मन्त्रः पूर्ववत् वर्तते श्रीसामाया यामा सा स्वी तानो ज्ञेया ज्ञेया नो सा या लीला लाली यामा या ज्ञे लीला लाली लीला ज्ञे। अस्य अनुग्रहयन्त्रेण रक्षा भी भवति। तो अत्र मृत्युजय नेतृतन्त्रे लिखितं रक्षा एव दीक्षा अपेक्षते। यदि तत्र यदि आत्मरक्षा रक्षा एव न भवति तर्हि तस्य दीक्षा अपि न दीक्षा एव रक्षा भवति। अत एव अस्य यन्त्रस्य अपि बहुमाहात्म्यं वर्तते। अनुग्रहलेखनद्रव्याणि यथा अनुग्रह यंत्रम कथम लिखे लाक्षा भी लाक्षा देशभाषा चपड़ाई के नाम देया कंकुमैरवा विलिखतु धवले चांशुके स्वर्णपट्टे स्वर्णपटले फलगे और यदवा पट्ट क्षौम वस्त्रे स्वर्णमय्या लेखन्या ईदृशं मंत्रं विलिखेत दृढ़मपि गुडिके कृत्य संधारयेत्। मंत्रं विलिख्य तस्य गुडिकां निर्माय कंठे यद्वा उत्तमांगे तस्य धारणं कृत्वा स अस्य मंत्रस्य धारकः पाप्मना सर्वपाप्मना विनिर्मुक्तः मुक्तः जायते। तस्य पुत्र पौत्र धनधान्य समृद्धिर्भवति दीर्घकालं च तस्य जागर्ति दीर्घं वयः दीर्घः अपि तस् दीर्घकालं यावत् जीवति और सर्वेभ्यः पाप्मभ्यः उत्तीर्णः भवति। खण्डेष्वेकाशीति मध्यसानवे पठितम् अनुग्रह यंत्रम और चतुष्षष्ट्यंशेवा क्रमविदथ लक्ष्मी मनुममुम् शिवात्यं नैऋत्यादिकमपि च तूर्णामृतवृतम् बहिस्वच्छे पट्टे कनकविहिते पूर्वविधिना लिखित्वा जप्त्वा निक्षिपत श्रितधीर्यत्र तदिदम्। अनुग्रह तृतीयः वर्तते। चतुष्षष्ट्यंशे क्रमः यः क्रमं जानाति सुंदर सुवर्णपटले यद्वा श्वेतवस्त्रखण्डे नवरेखा ऋजुः नवतिर्यकरेखाम् आहत्य चतुष्षष्टि कोष्ठात्मकं यन्त्रं विलिख्य तेषु मन्त्रेषु ईशानकोणम् आरभ्य प्रादक्षिण्यक्रमेण लक्ष्मीमन्त्रं श्री सा माया यामा साश्री तो एनं लिखित्वा तदनन्तरम् ईशानादि चतुर्षु दिक्षु अमृतबीजं ठं वम् अनेन पुटितां तूर्णाम् अर्थात् त्वरितां तो ठं त्वरिते वम् एवं लिखित्वा एनं यन्त्रं यत्र क्वापि स्थाने स्थापयेत् चेत्
तत्र निरन्तरसमृद्धिर्भवति, धनधान्यसमृद्धिः, वृष्टिः, सुकाल इत्यादीनां तत्र वृष्टिः अतिवृष्टिः इत्यादिकं न भवति, दुर्भिक्षं तत्र न भवति, यत्र ईदृशं यन्त्रं विलिख्य स्थाप्यते। और अनेन अमृत और हकार वकार इति तूर्णा इति नाम त्वरिता इति एव पर्यायः अत्र स्वीकृतम्। अनेन हिन्द्याम् अस्य येन अनुदितं चक्रम् अनुग्रह संज्ञं मंत्री देशेत्र संपदो वितरम् अविरतम् शोधरफलदायिन्यो भवन्ति शस्यर्धिकाल वृद्ध्यात्या। इदानीं श्रीकरत्वरिता यन्त्रम् यदुपद्रवादिनाशनाय तदनन्तरं तत् उपद्रवादि प्रशमनार्थं साध्यानां रक्षाकरं तदनन्तरं संपत् इत्यादि संपत्तिकरः मंत्रः। ओंकारैः साध्यसंज्ञां विलिखतु तददाः कर्णिकायां च शिष्टान् अष्टौ वर्णान् दलेष्वा रचयतु हरमायां त्रिषु वेष्टयित। कुंभतं यन्त्रमेतत् सरजसपुटितं सर्वरक्षा प्रसिद्ध्यै कृतं रक्षोपसर्गप्रशमनफलदं श्रीकरं वश्यकारी। तो त्वरितायाः श्रीकरवशीकरणादि यन्त्रम् एवं भवति। अत्र मध्ये ह्रींकारं लिखित्वा वर्तुलं लिखित्वा अष्टदलपद्मं विरचय्य तत्र देव्याः हुंखे चच्छेत् शास्त्रीय हुंक्षति अष्टदेवीनां तत्र लेखा भवति। प्रथमे वर्तले हृल्लेखाया हकार रकार ईंकार इत्येषां पृथक् पृथक् लेखनं भवति। ये देव्याः श्रीकरं यन्त्रम्। मध्ये ह्रींकारः अष्टदलेषु हुंखे चिच्छेक्षाश्री हुंक्षे भट् और ह्रींकारः प्रथमे वर्तुले द्वितीये वर्तुले तृतीये वर्तुले अकार रकार ईंकार इति लिखिते सति एनं मन्त्रं कुम्भस्योपरि संस्थाप्य अस्य पूजनेन पूजनस्य फलं किं भवति? शक्तिवेष्टि श्रीवेष्टितं दुर्गा बीजेन वेष्टयति। दुर्गा बीज इति ह्रींकार एव क्वचित् भवति, क्वचित् दुम् बीजे। अत्र यदि उपद्रवाणां शान्त्यर्थं क्रियते तर्हि तार बीजेन वेष्टयेत्, और ये दुम् बीजेन यदि धनम् अभीप्सते तर्हि दुम् बीजेन वेष्टयेत्। यदि धनस्य प्राप्तिम् इच्छति तर्हि श्रीबीजेन वेष्टयेत्। वशीकरणार्थं ऋल्लेखया वेष्टनम्। इतनिगदितकृत्या पूजयेत् तोतलाया। अस्य देव्याः तोतला, त्वरिता और तूर्णा इत्यादि बहवः पर्यायाः सन्ति। अतएव इति निगदितकृत्या पूजयेत् तोतलायाः मन्वनिदिनमेनम् आनयेन मानवो यः स तु जगति समग्रां संपदं प्राप्य देहा परिमदिततरात्मा युक्तधी मुक्तिमेति। देवी पुराणे क्वचित् लिखितं रामचंद्र शर्मा कस्मिंश्चित् स्कन्धे देवी उपासकेभ्यः यंत्र मंत्रादीनां यत् फलं भवति तत्र अर्थवादः न करणीयः। देवी उपास्तौ एवं विधा नियमः वर्तते यत् देव्या यंत्र मंत्रादि अनुग्रह देव्याः निग्रह अनुग्रह इत्यादि प्रसंगे अर्थवादः न करणीयः। ब्राह्मणेभ्यः तु क्वापि न करणीयः। पुराणादिषु यदा ब्राह्मणेभ्यः अर्थवादः न क्रियते, अमुकस्य प्रसंगस्य अमुकस्य अमुकलीलायाः चिन्तनेन एवं विधाः फलं भवति इति अर्थवादः ब्राह्मणेभ्यः न क्रियते। यदि शास्त्रे लिखितं शास्त्रवाक्यानि तत्र शास्त्र निश्चयदार्ढ्यम् एव ब्राह्मणेभ्यः जीवितव्यम्, उपजीवितव्यम्। तद्वत् ये ब्राह्मणेषु अपि ये शक्ति उपासकाः सन्ति तेभ्यः शाक्तागमेषु यत्किमपि वर्तते तत् रोचनार्थं फलश्रुतिः इति ब्राह्मणेभ्यः न क्रियते, नो चेत् तत्र तेषां कश्चित् प्रत्यवायः अपि भवति इति लिखितं देवीपुराणे। देवी भगवती सर्वं प्रामाणिकमेव आचार्य, अन्वर्थः इति निगदितकृत्या पूजयेत् तोतलाया मनुदिनमनुमेनं मानयेन् मानवो। यः प्रतिदिनं
निगदित रीत्या यः तोतलायाः त्वरिताम्बिकायाः अर्चनां करोति स जगत्यां यत्किमपि समग्र संपदं प्राप्नोति और देहापदि तत्र मृत्यु तत्र अ, अनन्तरं देहापाते स मुदितरः युक्तधि मुक्तिम् एति। वज्रप्रस्तारिणी नित्या मंत्रोद्धारः। इदानीं नित्या मंत्रस्य अत्र यद्यपि नित्या नीलपताका विजया इत्यादि मंत्राणाम् अत्र क्रमशः नास्ति, येषां स्वतन्त्रोपास्तौ अपि प्रपञ्चसारः ग्रन्थः प्रमाणं वर्तते। ये तु श्रीविद्याङ्गत्वेन एतेषाम् अनुष्ठानादिकम् इच्छन्ति तेभ्यः स्वातन्त्र्येण तन्त्रराज तन्त्र इत्यादीनि तन्त्रराज तन्त्र इत्यादि ग्रन्थाः परिशीलितव्याः। कश्चित् सम्यग् दीर्घे अधरकाग्न्यो दीर्घे त्यक्ष्रीलत् श्रीलद्दत् द्रलान्त्यशिवाः द्र्यलान्तशिवा अवितः शक्तिनिरुद्धो द्वादशवर्णोऽयमीरितो मन्त्रः। अत्र नित्यायाः नित्यामन्त्रः अत्र एकस्तु स्मरदीर्घे अर्थात् ह्रीङ्कारः शक्तिः निरुद्धः पुटितः स्मरः क्लीङ्कारः क अग्निः त्य इति श्रीं ओम त्य श्वेल दद्र अन्त्यवर्ण एवं शिववर्णेभ्यः द्वादशाक्षरमन्त्रः नित्याम्बिकाया वर्तते। गुरुसुन्दर्याः अनन्तरं भवति नित्या अर्थात कामेश्वरी भगवानी त्रिगुणा भैरुना वनिवासिनी महावज्रेश्वरी शिवदूती त्वरिता कुलसुंदरी नित्या दशमी नित्या नित्या भवति। तो नित्या मंत्रस्य अत्र वर्तते असक ये अस्य मंत्रः अत्र उद्धारः कृतम्। उद्धारः भवति ऋल्लेखा नित्यक्लिन्ने ऐं क्रों नित्यमदद्रवे ह्रीं ये द्वादशाक्षर मंत्रः अस्य नाम वज्रप्रस्तारिणी नित्या इति वर्तते। नित्या मंत्रसदेष्टात्री वज्रप्रस्तारिणी इंदिरा लक्ष्मी वर्तते। अस्य उपासनया साधकाः भोगं मोक्षं च प्राप्नोति। नित्याया उपासकः यावदायुः दारिद्र्य रोग दुख दौर्भाग्य जरा अकाल मृत्यु इत्यादिभ्यः विरहितः सन् आनंदेन सुखं जीवति। वस्य न्यासः द्वाभ्यां चैकेयेन अर्थात् अस्य विनियोगः अंगिरा अत्रि त्रिष्टुप वज्रप्रस्तारिणी ऋषयः ह्रीं बीजं ऐं शक्तिः न्यासः और मंत्राक्षरीः अंगुल्यादिन्यासं कुर्यात्। तदनन्तरं विवरणानुसारेण ऋष्यादिन्यासः अंगिरसे नमः ऋषसे त्रिष्टुप छन्दसे मुखे वज्रप्रस्तारिणे हृदये ह्रीं बीजाय गुह्ये। अच्छा जी, क्वासंत इंदुकला इतः पठ्यतां जी। जी जी स्वामी जी। इंदु इंदुकला इत्यस्मादभिः पठ्यते। इंदुकला कलितोज्ज्वलमौलिर्मारमदाकुलितायुगनेत्रा कोणितसिन्धुतरङ्गितपो तपोद्योति
तभानुदलाम्बुज संस्था दोर्दाड़ी मथाय कपाशा सांकुप कपाल समेता कौन दुकूल विलेपन माल्या कौन तरा भवतो वधु देवी। इंदुकला कलितोज्ज्वल मौलि उज्ज्वल मौलि मकुट खचित रत्नादिभिः ज्वाज्वल्यमानं मूर्धनि उत्तमांगम मूर्धनि स्थानम इंदुकलया अर्थात चंद्ररेखया शोभायमानं वर्तते। मारमदाकुलिता युग नेत्र मारमद मारः कामदेवः तस्य मदेन आकुलित नेत्रद्वयः नेत्रयुगवती शोणित सिंधु तरंगित पोत शोणित सिंधु तरंगित पोत शोणित रक्तवर्ण यथा सागरे तरंगायमानः यथा पोता नौका भवति द्योतित भानुदलाम्बुजसंस्था तादृशे दशदलकमले भानु द्वादशदलकमले भानु द्वादशदलकमले सा भगवती का नित्यक्लिन्ना भगवती वज्रप्रस्थारिणी नित्यक्लिन्ना तस्य उपरि सुखासीना वर्तते। शोणित सिंधु तरंगित पोत द्योतित भानुदलाम्बुज संस्था दोर्धृत दाढ़िम सायक पाशा हस्ताभ्यां दाढ़िम सायकः दाढ़िम पुष्पस्य सायकः बाणं बाणः पाशाः पाशा यस्य हस्ते सा दो दोर्भिः हस्ताभ्यां दाढ़िम सायकः ये दाढ़िमः भवति दाढ़िमः किं भवति ये अनार इति देशभाषायां तस्य पुष्पेभ्यः निर्मितं सायकं बाणं धारयति और पाशं धारयति। साङ्कुश चाप कपाल समेता एकेन अंकुशः अपरेण चापः धनुषं यद्वा चाप इति पाशः अंकुशः चापः धनुः कपाल समेता एकेन कपालं यस्मिन् ये पानपात्रम् एवं ये भवति षड्भुजा दाढ़िम सायकः पाशाः अंकुशः चापः कपालः और द्विभिः सायक दाढ़िम सायक पाशा इति आहत्य कति षड्भुजा भवन्ति। शोणदुकूल विलेपन माल्या रक्तदुकूलेन परिवेष्टिता रक्त संपूर्णे गात्रे रक्त कुंकुमेन संपूर्णं गात्रम् उपलिप्तं शोणतरा भवतो वतु देवी और स्वतः या अतीव रक्तवर्णा तादृशी देवी अस्माकं रक्षां कुर्यात्। अच्छा पठ्यतां स्वत्वा नित्यां देवीमेवं जी हाँ। मृत्वा नित्यां देवीमेवं प्रजपेन्मनृतः आयुतं जुहुयादन्तेन्द्रिप तरुसमिधा घृतेन वा पृथ्यै शक्तिपीठे पूजया देवी कुसुमानुलेपनैरुणैः स्वयमप्यलङ्कृतां धूपदीपे निवेद्यताम्बुलैः। हिल्लेखाकलेदिनी नंदा छोमणी मदनापरा निरंजना पीठे पूज्या देवी शक्तिपीठे पूज्या देवी कुसुमानुलेपनैर अरुणैः शक्तिपीठं निर्माय अत्र श्री दिव्या यन्त्रमपि अग्रे वक्ष्यति। तादृशे पीठे देवीं संस्थाप्य कुसुम इत्यादिभिः सम्पूज्य स्वयमपि अलङ्कृताङ्गः त्रैपुरीकृतविग्रह यस्याः देवतायाः पूजनं क्रियते तादृशं वस्त्राभरणं स्वयमपि धार्यते। एवम् अलङ्कृताङ्गः सधूपदीपैर्निवेद्यता नैवेद्यताम्बूलैः भगवतीं समर्चयेत्। तो भगवत्या अंगदेवता का सन्ति एका रिल्लेकी रिल्लेका क्लेदिनी नंदा शोभिनी मदनातुरा निरंजना रागवती क्लिन्ना मदनावती मेघला द्राविणी द्राविणी वेगवती स्मरा एता द्वादश पुरा प्रोक्तं द्वादश दल पद्मस्य अभ्यन्तरे स्थिता देवी पूज्यते। द्वादश कमलस्य द्वादश कमलस्य कर्णिकायां भगवती आसीना और भगवत्य द्वादश दलेषु हृल्लेखादीनां द्वादश देवीनां स्थितिर्भवति। अंगैः शक्तिभिराभिर्मात्रकाभिः आशाधिपैः क्रमात् पूज्या।
अंगशक्तया हृदयशक्ति, शिरोशक्ति, शिखाशक्ति, कवचशक्ति, नेत्रशक्ति, अस्त्रशक्ति, आशादिवा इंद्राग्नियवनिरति वरुणवायु कुबेरादय भक्तिभरानतपपुषा भवभंगाय मंत्रिणा अहरह प्रतिदिनं पूजना मंत्रिणा दीक्षामारभ्य तद्दिनम् आरभ्य दीक्षासमयम् आरभ्य प्रतिदिनं देव्याः वज्रप्रस्तारिणी नित्यायाः पूजनं क्रियते। तेन स्य फलं किं? दारिद्र्यरोगदुःखैर्दौर्भाग्यजरापमृत्युदोषैः अस्पृष्टः येषां स्पर्शः अपि न भवति, निरपायः तस्य अपायः अपि न भवति, जीवति मंत्री भजन्निमं मनुजः। यदि मनुष्यः अस्य मंत्रस्य भजनं कुर्यात् तद्दारिद्र्य रोग दुःख दौर्भाग्य इत्यादिभिः कदानीमपि न बाध्यते। इति रीता लोकहिताय वज्रप्रस्तारिणी मंदिरमिंदिराय या सर्वनारी नरराजवर्ग सम्मोहिनी मोहनबाणभूता। ये तो स्पष्टम लोकहिताय वज्रप्रस्तारिणी इंदिराया, ये अत्र नित्या वज्रप्रस्तारिणी नित्या अपि लक्ष्म्या एव स्वरूपं भवति इति प्रतिपादितम्। या सर्वनारी नरराजवश्य वर्गाणां सम्मोहिनी सम्मोहनाय मोहनबाणभूताया नित्या भगवती वर्तते, तस्या वज्रप्रस्तारिणी नित्यायाः वृत्तान्तम् एतावता प्रतिपादितम्। निद्रयोरन्तरात्यक्लिन्ने मदास्युश्च वैशिरः मायादिकस्तथा वर्णद्वन्द्वैश्चाङ्गविधिस्मृतः। निद्रयोरन्तरा नित्य मदद्रवे नित्यक्लिन्ने इत्यादिभिः शिराशिखा कवच नेत्र अस्त्र इत्यादि न्यासं कुर्यात्। रक्तांशु कुसुममेवादिभिः लेपादिका सेन्दुमौलिः सुद्यतवक्त्रा मदविवश समा घूर्णिता तीक्ष्णा च दोर्भिपाशाङ्कुशयुतकपालाभया पद्मसंस्था देवी पायाद अमितकलदा नित्यशः पार्वती वा। ये पार्वती भगवती या हस्ताभ्याम पाशंकुश इतरेभ्यः हस्तेभ्यः कपाल अभय इत्यादीनि धारयन्ति इत्यादीनि धारयति। और पद्म संस्था पद्म मध्ये द्वादश दल पद्म मध्ये या आसीना सा देवी अमितफलदा देवी नित्यशः सा भगवती पार्वती अस्माकं रक्षां कुर्यात्। दीक्षित प्रजपेत लक्ष्यम मनुमेन मृते ततः। ये नित्यक्रीडा वज्रप्रस्तारिणी भगवत्याः एकलक्ष परिमितं मंत्रं जप्त्वा तेनैव आहुतिं दत्त्वा मधुकपुष्पे मधुक भवति महुआ इति देशभाषायाम् एभ्यः आहुतिर्दत्त्वा स्वाद्वक्त्वैरति अयुतं स्वादु त्रिमधुरेण एकदशसहस्र हविषाथवा यद्वा स्वाद्वक्तैरयुतं हविषा वा आहुतिं दत्त्वा पीठं पूर्वदभ्यर्च पीठः पुरा प्रोक्तं मध्ये भगवती तस्य हृदयादिषडङ्गदेवता। तदनन्तरं तस्य द्वादशदलेषु ये हरिल्लेखा इत्यादि भगवत्या देव्याः द्वादश देव्याः सहचर्याः सन्ति। और तदनन्तरं शक्तिः लोकपाल इत्यादीनां नित्या निरञ्जना क्लिन्ना क्रीडिनी मधुरातरा द्राविणी च द्रविणा शक्तयो मतः। लोकपालानाम् अंगैश्च लोकपालैः देवीं समाहिताम् आराधयेत। तदनन्तरं प्रजपेत प्रमदां विचिन्तयां वा शयनस्थो मधुवित्सहस्रमानं निशिमार्षिणी मुखा हतांगी नचिरा समदविपला समेति। नित्या वै सदये देव्याः कामपुरुष चतुर्विध पुरुषार्थ परत्वाक देवी मंत्राणां तत्र धर्मार्थ काम इत्यादीनां काम पुरुषार्थ सिद्ध्यर्थम अपि देव्या एव अनया रीत्या योषिदादि साधने देव्याः मंत्रजपादिकं कुर्यात्। तस्मात् शुभमतयो भजन्तु नित्यं जपार्चाहुत समुपासना विशेषैः स्वर्णपट्टे अथवा भूर्जे पाशबीजेन वेष्टयेत् शक्तिबीजं साध्यनाम तन्मध्ये परिकल्पयेत्। स्वर्णपट्टे भूर्यवस्त्रे पाशबीजं भवति। आम बीजेन यत् आम भवति देव्याः पाशः ह्रीं बीजेन वा वेष्टयेत्। शक्तिबीजं साधे हृल्लेखया तन्मध्ये साध्यनाम तस्य मध्ये लिखित्वा
केसरेषु पाशशूलिबीजे प्रादक्षिण्येन लिखेत् वर्णांशाद वंशा मंत्रवर्णांश इत्यादीन दलमध्येषु बाह्यतः विलिखेत् वृते स्वाहा पदेनापि षोडशाक्षर विद्यया पाशाङ्कुशाढ्यया पूर्वं प्रोक्तया वेष्टयेत् अपि षोडशाक्षर विद्यया पाशाङ्कुश युतया अनया विद्यया भेष्टनं कृते सति अंकुशस्मरबाणानां बीजाद्यम् अंकुशः क्रौं स्मरः क्लीं बाणानां याम्नां लां वां सां यद्वा द्रां द्रीं क्लीं ग्लौं सः बीजाद्यं शक्तिपाशयोः आद्यं बीजम् आम ह्रीं यद्वा केवलं ह्रीं सहस्रं प्रजपेत् एवं चिन्तनं कृत्वा यन्त्रं मण्डलं निर्माय भगवत्या पूजनं कृत्वा विद्येशीं वीरमानसः स्थिरेण तत् विगतभिः ब्रह्मचर्यव्रते स्थितः इत्यादि रीत्या एकसहस्रवारम् अस्य जपं कुर्यात् तेन साधितेन मन्त्रेण सर्वं सिद्ध्यति इति त्वरिता नित्या वज्रप्रस्तारिणी नित्यायाः वृत्तान्तम्। इदानीं चतुर्दशमे पटले दुर्गामन्त्रस्य साधनादिविधिः वर्तते। अथ वक्ष्यामि दुर्गायां मन्त्रान् साङ्गान् सदैवतान् सजपार्चा हुतविधीन् प्रीत्यर्थं मन्त्रजापितान्। दुर्गा मन्त्रस्य अङ्गानि देवता जप अर्चा इत्यादीनां विधानं वर्तते। तो दुर्गा मन्त्रः किं तारः भवति हृल्लेखा यद्वा ओंकारः माया भवति हृल्लेखा अमरेशो द्रिपीठस्थो अमरेशः दकारः अद्रिपीठः ओकारः तस्य उपरि दुम् स एव च विसर्गान्तो गायै नत्यन्तिको मनो। तो अत्र यदि दुम् यत्र यदि अनुस्वारः भवति तर्हि दुर्गाम्बिकायाः और यदि सानुस्वारः भवति यदि सविसर्गः भवति तो अस्य नाम गायै तत्र दुः इति कृत्वा गाये और नतिः नमस्कारः। यदि केवलम् अनुस्वारः तर्हि तामन्त्रः तावदेव भवति एकबीजाक्षरम्। और यदि अस्य नहीं ये संपूर्णं पारः ओं माया ह्रीं बिंदुः अमरेशः ओं बिंदुः अमरेशः ओं और अद्रिः दकारः और तत्र भवति दोम् इति बीजं तदनन्तरं दकारः उकारः विसर्गः अर्थात दुः और नत्यन्तको नमः। तो विसर्गान्तो गाये दुः इत्यस्य अन्ते गाये तत्र रेफः उपरि आगमिष्यति जलतुम्बिका न्यायेन दुर् इत्यस्य गाये दुर्गायै नतिः नमः। तो एवं ओम ह्रीं दुं दुर्गायै नमः इति मन्त्रस्य स्वरूपं निष्पद्यते। दुर्गास्य देवता छन्दस्य दुर्गा देवता गायत्री छन्दः नारदः मुनिः तारः माया च दुर्गायै यमाद्यन्ताङ्ग कल्पना राम ह्रीं रूं दां दीं अनेन अंगादिन्यासं अस्य ध्यानं किं वर्तते पठ्यतां भवि शङ्खारिजापचरभिन्नकरां त्रिनेत्रां शङ्खारिजापसरभिन्नकरां त्रिनेत्रां तिग्मेतरांश शुक्लया विलसीत् किरीटां सिंहस्थितां सकलसिद्धनुतां च दुर्गां दुर्वानिभां दुरितवर्गहरां नमामि। शङ्खारिजापशरभिन्नकरां शङ्खः हरिः चक्रं चापः शरः अर्थात बाणाः एभ्यः शङ्ख हरि चाप शर इति चतुर्भुजा दुर्गा वर्तते। एकेन शङ्खः द्वितीयेन चक्रं तृतीयेन चापः धनुः चतुर्थेन शरः बाणम् एतान् दोर्भ्यां हस्ताभ्यां धारयति और नेत्रत्रययुता तिग्मेतरांशु कलया विलसति किरीटां तिग्मेतरः भवति चन्द्रमा तस्य अंशुकलया यस्याः किरीटं
मौलिः खचितं सिंहे सिंहोपरि स्थिताः सकलसिद्धेभ्यः या स्तूयमाना नुता तादृशीं दुर्गां दुर्वानिवां श्यामवर्ण दुर्वानिवां दुरितवर्गहरां नमः। दुरितवर्गस्य पाप्मनां यः वर्गः तां तां नाशयित्रीं तां नाशयन्तीं भगवतीं नमामि। तो अभिषेकं विधाय अष्टलक्षं अस्य जपं कुर्यात्। तदनन्तरं घृतेन दशांशं और संयुतेन पयोन्धसा अंधसा पयोन्धसा घृत पयसा पयसा मधुत्रययुक्तेन तिलेभ्यः पयसा पायसेन होमं कुर्यात्। अष्टसाहस्रसङ्ख्येन तिलैर्वा मधुराप्लुदे पीठार्चायां प्रयष्टव्या। पीठं निर्माय तस्य अर्चा अष्टसहस्र तिलैः पूजनं कुर्यात्। तत्र नवशक्तीनां पूजनं कुर्यात्। काताः नवशक्तयः प्रभा माया जया सूक्ष्मा विशुद्धा नन्दिनी सुप्रभा विजया सर्वसिद्धिदा एतासाम् अभ्यर्चनां कृत्वा ह्रस्वत्रयक्लीबरहितैश्च स्वरेरिवाम्। क्लीबरहितैः लिरीं लिरीं ह्रीं ह्रीं लिरीं लिरीं इत्येभ्यः एतान् वर्जेभ्यः रसत्रय अर्थात ई अ और ई रसत्रय अ ई ए ओ एतान् विहाय द्वादश नवस्वराः अवशिष्यन्ते। तेभ्यः दिव्याः एतासां प्रभामाया जया इत्यादीनां आवरणदेवतानां पीठदेवतानां शक्तीनाम् अर्चनां कुर्यात्। अर्चायाः अनन्तरं रसत्रक्लीबरहिते तारान्ते वज्रभाष्य ओम वज्र नख दंष्टायुधाय महासिंहाय इत्युक्त्वा वरमाः वरमास्त्र नतयः क्रमात् ओम फट अस्त्राय फट यद्वा ओम फट स्वाहा या ओम फट नमः। वज्र नखदंष्ट युध किं भवति ओम फट नमः। ओम फट नमः इत्यनेन महासिंहस्य मंत्रेण सिंहं पूजयेत् और सिंह मंत्रोयमित्येवं संप्रोक्ता पीठकल्पना। तो एवं भगवत्याः दुर्गाम्बिकायाः पूजन विधानं वर्तते। अंगैः स्यादावति पूर्वा द्वितीया शक्तिभिः सर्वादौ अंगैः हृदयदेवी सर्वदेवी शकादेवी कवचिदेवी नेदेवी वसुदेवी आसां पूजनं प्रथमावृत्तिः। द्वितीया ये शक्ति पुरा प्रोक्ता प्रभा माया जया सूक्ष्म इत्यादि भी नवशक्ति भी द्वितीयावरणम। तृतीयावरणम अष्टायुधे अष्टायुधाः शंख चक्र पाश और पाश पाशबाणाः चापबाणाः एभ्यः। तो तत्र पाशाङ्कुश इत्याहत्य अष्टौ भवन्ति। अत्र पुरा यद्ध्यानश्लोकं प्रोक्तं तस्मिन् यद्यपि चतुर्बाहुः एव वर्तते किन्तु तत्र पाश अंकुश इत्यादिकं अधिकं युज्य चक्र शंख गदा गदा और पद्म शंख चक्र गदा पद्म पाश अंकुश शरा धनुः एवं अष्टायुधा। तदनन्तरं शक्तीनां बहिः भवति आयुधाः। आयुधेभ्यः तेषां बहिः आयुधेभ्यः बहिरात् लोकपालैः चतुर्थ्यन्ते। इन्द्राय नमः गणये नमः यमाय नमः इत्यादि तस्य बहिः वज्र शक्ति दंड इत्यादि तेषां आयुधानां पूजनं कुर्यात्। पंचमी च दुर्गा यजनमीदृशम्। एवं भवति दुर्गाम्बिकायाः पूजनं यजनं। तो दुर्गाम्बिकायाः पूजनं कृत्वा श्री जया विजया कीर्ति पीति प्रभा श्रद्धा मेधा श्रुति एतासां पूजनं कुर्यात्। शङ्खचक्र गदा खड्ग पाश अंकुश वर अत्र गदा खड्गा अपि वर्तते। शंख चक्र गदा खड्ग पद्म इति स्थाने खड्गा पद्मनै शंख चक्र गदा खड्ग पाश अंकुश शरः धनुः एवं आहत्य अष्टाउ आयुधाः
अष्टायुधानां पूजनं कुर्यात् दुर्गा दुर्गतिहारिणः दौर्गा दुर्गतिहारिणः अष्टायुधाः प्रोक्ताः। इत्थं दुर्गा मनौ जापहुता च विप्रसादिते मन्त्रीन्दिरावान् भवति आढ्यः भवति दीर्घायुर्भवति दुरितानां पाप्मनां नाशं करोति न तेषां दुष्कृतं किंचित दुष्कृतोत्थानचापदः भविष्यति न दारिद्र्यं न चैवेष्टवियोजनं चंड्यां चंडीपाठे वर्तते न वा। ये नित्य दुर्गार्चन निरताः सन्ति यदि न कुर्यात् दीक्षां गृहीत्वा यदि चंड्याः दिव्याः वा पूजनं प्रत्यहं न करोति या न पूजयते किं वदति तस्य भस्मी तस्य पुण्यानि भस्मीसात् कुरुते नृप यो न पूजयते भक्त्या ये वर्तते दुर्गा सप्तशत्यामेव यो न पूजयते नित्यं चंडिकां भक्तवत्सलां भस्मीकृत्यास्य पुण्यानि नाशयेत परमेश्वर। यः प्रत्यहं दिव्या पूजनं न करोति तस्य पुण्यां नाशयति यस्य प्रत्यहं करोति तस्य एवं भवति न तेषां दुष्कृतं किंचित् दुष्कृतोत्थानचापदा भविष्यति न दारिद्र्यं न चैवेष्टवियोजनम्। तो एवं दुर्गतिहारिण दुर्गा मनौ जापोतार्चनाभिः प्रसादिते इंदिरावान् भवति दीर्घायुर्भवति दुरितान् पाप्मा जयति नाशयति यान् यान् इच्छति कामान् स तान् तान् आप्नोति यत्नतः कामनानाम् अक्लेशतः सिद्धिः कामानाम् अक्लेशतः सिद्धिः इति मंत्र सिद्धस्य लक्षणानि तंत्रांतरेषु प्रोक्तम्। यान् यान् इच्छति विधाय विधिना तेन कलशं प्रविशेचयेत् विधिपूर्वकं कलशं विधाय घटस्थापनं कृत्वा तस्मिन् एतासामेव देवतानाम् आह्वानादिकं कृत्वा तत्र पंचषट् आवरणानाम् अंगदेवतानाम् आयुधानां दिक्पालानां तेषाम् आयुधानां पूजनादिकं विधाय यः यम् अभिषिञ्चति आचार्यः यम यमसौ भूतवेतालपिशाचाद्यै समुच्यते राजाभिषिक्तो विधिना सपत्नान्नवनाजये यदि सपत्नेभ्यः शत्रुभ्यः बहुविप्लव्यते बाधा क्रियते तो अनेन घटस्थापनं कृत्वा विधिपूर्वकं राज्ञाम् अभिषेकं कुर्यात् तेन सपत्नान् शत्रून् पराजयेत् पराजय शत्रून् शत्रून् जयति अमुना विधिना कृताभिषेका ललना पुत्रमवाप्नुयात् विनीतम्। तो अनया विधिना यस्य अभिषेकः भवति सः विनीतं पुत्रं मनो किं पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं पत्नीं प्राप्नोति विनीतं पुत्रं प्राप्नोति तिलसर्षपैः हवनात् सहस्रदितयैः आशु भवे च गर्भरक्षा। तो ये तावता अभिषेकस्य फलम् और एक सहस्र हवनेन सर्षपेण गर्भरक्षा भवति गर्भेश यदि गर्भिण्याः रक्षा क्रियते अनयैव जपाभिषेको होमक्रियया स्यात् अनुरञ्जनं जनानां। यदि अनया विद्या अर्थात ह्रीं दुं दुर्गायै नमः इत्यनेन यदि जपः अभिषेकः क्रियते तर्हि सर्वेपि जनाः तं स अतीव शोभायमानः जनानां कृते अतीव प्रीतिकरः मनोहरः जायते। भजतां सकलार्थसाधनार्थं मुनिवर्यः परिकल्पितोऽयमादैः मादौ उत्तिष्ठपदं प्रथमं पुरुषी ततः किं पदं स्वपिषयुतं वयमपि मेन्ते समुस्थितम् इत्युपचार्य यदिदं प्रवदेत शक्यमशक्यं प्रोक्ता तन्मे भगवति निगद्य शमयपदं प्रोक्ताठाद्वितययुतं सप्तत्रिंशादक्षरो मनुः प्रोक्तः। इदानीम् अस्य वनदुर्गा मन्त्रस्य अस्य प्रसंगः भविष्यति। अस्य आरण्यकः ऋषिः अनुष्ठुपछन्दः वनदुर्गा देवी और एतेषां न्यासादिकं कृत्वा अस्य मूलं मन्त्रम् उत्तिष्ठ पुरुष किं स्वपिषि यद् भयं मे समुपस्थितं यदि शक्यमशक्यं वा तन्मे भगवति शमय शमय स्वाहा इत्यस्यापि अनुष्ठानं वर्तते अनुष्ठानं क्रियते। अस्य अनुष्ठानविधिः विधिं श्वः विचारयिष्यामः।
अद्य एतावता विरमिष्यामः। ओम नमो हम पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानंदरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घन स्वात्मा परमार्थावभासि नारायण आचार्य श्रमण से संपत्ति नारायण नारायण नंदन